वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्ति
पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्।
तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं
दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम्
शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं
चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं
दूरीकृतसितार्ते प्रगटीकृत रामवैभवस्फूर्ति दारितदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ते प्रगटीकृत रामवैभवस्फूर्ति दारितदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ते प्रगटीकृत रामवैभवस्फूर्ति दारितदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं
वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं
दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ती प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्
शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ते वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ते वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ते वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं
चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छम् जातानन्दाश्रपुलकमत्यच्छम् सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छम् जातानन्दाश्रपुलकमत्यच्छम् सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे।
दूरीकृतसितार्ती प्रगटीकृत रामवैभवस्फूर्ति दारितदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ती प्रगटीकृत रामवैभवस्फूर्ति दारितदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे। दूरीकृतसितार्ती प्रगटीकृत रामवैभवस्फूर्ति दारितदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं
वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयैच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृश्यं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति वीताखिलविषयैच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं
दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताद्यं वातात्मजमद्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपुरपुरितपाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदल विपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसितार्ति प्रगटीकृतरामवैभवस्फूर्ति दारीतदशमुखकीर्ति पुरतो मम भातु हनुमतो मूर्ति। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग भवति।